श्रीदेवी महागौरी स्तोत्रम्। श्वेते वृषे समरूढा श्वेताम्बराधरा शुचिः महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा गौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। सर्वसंकटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीम्। ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुख शान्तिदात्री धनधान्यप्रदीयनीम्। डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीम्। वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। श्वेते वृषे समरूढा श्वेताम्बराधरा शुचिः महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा गौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। सर्वसंकटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीम्। ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुख शान्तिदात्री धनधान्यप्रदीयनीम्। डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीम्। वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। श्वेते वृषे समरूढा श्वेताम्बराधरा शुचिः महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा गौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। सर्वसंकटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीम्। ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुख शान्तिदात्री धनधान्यप्रदीयनीम्। डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीम्। वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। श्वेते वृषे समरूढा श्वेताम्बराधरा शुचिः महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा गौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। सर्वसंकटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीम्। ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुख शान्तिदात्री धनधान्यप्रदीयनीम्। डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीम्। वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। श्वेते वृषे समरूढा श्वेताम्बराधरा शुचिः। महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा गौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। सर्वसंकटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीम्। ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुख शान्तिदात्री धनधान्यप्रदीयनीम्। डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीम्। वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। श्वेते वृषे समरूढा श्वेताम्बराधरा शुचिः। महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा गौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। सर्वसंकटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीम्। ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुख शान्तिदात्री धनधान्यप्रदीयनीम्। डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीम्। वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। श्वेते वृषे समरूढा श्वेताम्बराधरा शुचिः। महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा गौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। सर्वसंकटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीम्। ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुख शान्तिदात्री धनधान्यप्रदीयनीम्। डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीम्। वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। श्वेते वृषे समरूढा श्वेताम्बराधरा शुचिः। महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा गौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। सर्वसंकटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीम्। ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदीयनीम्। डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीम्। वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। श्वेते वृषे समरूढा श्वेताम्बराधरा शुचिः। महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा गौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। सर्वसंकटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीम्। ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदीयनीम्। डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीम्। वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। श्वेते वृषे समरूढा श्वेताम्बराधरा शुचिः। महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा गौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। सर्वसंकटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीम्। ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदीयनीम्। डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीम्। वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। श्वेते वृषे समरूढा श्वेताम्बराधरा शुचिः। महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा गौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। सर्वसंकटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीम्। ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुख शान्तिदात्री धनधान्यप्रदीयनीम्। डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीम्। वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। श्वेते वृषे समरूढा श्वेताम्बराधरा शुचिः। महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा गौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। सर्वसंकटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीम्। ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुख शान्तिदात्री धनधान्यप्रदीयनीम्। डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीम्। वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। श्वेते वृषे समरूढा श्वेताम्बराधरा शुचिः। महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा गौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। सर्वसंकटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीम्। ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुख शान्तिदात्री धनधान्यप्रदीयनीम्। डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीम्। वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। श्वेते वृषे समरूढा श्वेताम्बराधरा शुचिः। महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा गौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। सर्वसंकटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीम्। ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदीयनीम् डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीम् वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। श्वेते वृषे समरूढा श्वेताम्बराधरा शुचिः महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा गौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। सर्वसंकटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीम् ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदीयनीम् डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीम् वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। श्वेते वृषे समरूढा श्वेताम्बराधरा शुचिः महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा गौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। सर्वसंकटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीम् ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदीयनीम् डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीम् वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। श्वेते वृषे समरूढा श्वेताम्बराधरा शुचिः महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा गौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। सर्वसंकटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीम् ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदीयनीम् डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीम्। वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। श्वेते वृषे समरूढ़ा श्वेतांबराधरा शुचिः महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा गौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। सर्वसंकटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं। ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुख शान्तिदात्री धनधान्यप्रदीयनीं। डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं। वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। श्वेते वृषे समरूढ़ा श्वेतांबराधरा शुचिः महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा गौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। सर्वसंकटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं। ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुख शान्तिदात्री धनधान्यप्रदीयनीं। डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं। वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। श्वेते वृषे समरूढ़ा श्वेतांबराधरा शुचिः महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा गौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। सर्वसंकटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं। ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुख शान्तिदात्री धनधान्यप्रदीयनीं। डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं। वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। श्वेते वृषे समरूढ़ा श्वेतांबराधरा शुचिः महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा गौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। सर्वसंकटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीम्। ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदीयनीम्। डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीम्। वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। इति श्री देवी महागौरी स्तोत्रम्। श्री महागौर्यै नमः।